ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां मीमांसकमते अनुभवतिर्नास्ति इत्यंशः तत्र अस्माभिः दृष्टः अस्ति। इदानीं तत्रैव व्याख्यानं। ननु तन्मतेऽपि अतिरात्रे षोडशिनं गृह्णाति नातिरात्रे इत्यनयोः विरोधापत्तिरनिवार्या। ज्योतिष्टोमेन न यजेत इति लौकिकवाक्यस्य प्रामाण्यञ्च दुर्वारमेव इत्यत आह अस्मन्मते तु। परे नैयायिकादयः एवमापादयितुं प्रभवन्ति। अतिरात्रे षोडशिनं गृह्णाति नातिरात्रे इत्यत्र भवतामपि अनुपपत्तिरस्ति, यतोहि वेदः एव विरुद्धं वाक्यं वदन्नस्ति। अतः तत्र विरोधापत्तिः भवतां मते अस्ति एव। किञ्च ज्योतिष्टोमेन न यजेति इति लौकिकवाक्यस्य प्रामाण्यं भवतामपि वारयितुं न शक्यते इति एवं तैः प्रश्नः क्रियेत। तदर्थमुच्यते अस्मन्मते तु इति एवम् आरब्धम्। प्रथमतः नातिरात्रे इत्यत्र विरोधं परिहरति वक्ष्यमाणरीत्या इति अंशद्वयम् अत्र वक्तव्यम्। विरोधपरिहारः कर्तव्यः, एवञ्च लौकिकवाक्यस्य प्रामाण्यं वारणीयमस्ति इति। लौकिकवाक्यस्य क्षन्तव्यः अप्रामाण्यं न वारणीयं, प्रामाण्यं वारणीयमित्येवम्। प्रामाण्यं वारणीयमित्यस्ति स्थितिः। अतः तत्र उच्यते प्रथमतः अतिरात्रे नातिरात्रे इत्यनयोः वाक्ययोः विरोधः परिह्रियते वक्ष्यमाणरीत्या इति। षोडशिग्रहणे तद्व्यतिरेकेणैव क्रतुमहोपकारसिद्धेरप्यनुमानम् इति वक्ष्यमाणरीत्या अग्रे एवं निरूप्यते। तत्काले अयं सर्वोऽपि विषयः निरूप्यमाणः अस्ति, अग्रे निरूप्यमाणः अस्ति। तदनुरोधेन अत्र विरोधो नास्ति इत्यर्थः। प्रवृत्त्यभावेति प्रवृत्त्यभावप्रयोजक प्रवृत्तिसामग्रीविघटनाय इत्येवं पङ्क्तिरस्ति। प्रवृत्त्यभावप्रयोजकं यत् सामग्रीविघटनं, प्रवृत्त्यभावप्रयोजकं यत् सामग्रीविघटनं तत्र अन्वयः प्रवृत्तिसामग्रीविघटनम् इत्यर्थः। तदर्थं प्रवृत्त्यभावस्य प्रयोजकं यत् प्रवृत्तिसामग्रीविघटनं प्रयोजकत्वं विघटने अन्वेति, तादृशविघटनं तदर्थं विघटनाय तदर्थम् इत्येवं। क्रतुमहोपकारसिद्धनुमितेरेव इति एव शब्देन अनिष्टसाधनत्वस्य व्यावृत्तिः। तत्र अनिष्टसाधनत्वं वा बलवदनिष्ठ यद् उक्तम् बलवदनिष्ठ अनुबन्धित्वं नवीन प्राचीनमतरीत्या बलवदनिष्ठ अनुबन्धित्वम् आयाति, नवीनरीत्या तु अनिष्ट अनुबन्धित्वम् इत्येवम् अनिष्टसाधनत्वम्। एतेषां सर्वेषाम् अत्र वारणं क्रियते एव शब्देन। क्रतुमहोपकारसिद्ध्यनुमितेरेव तन्मात्रेणालम्, अन्यत् किमपि अनिष्टसाधनत्वं वा बलवदनिष्ठ अनुबन्धित्वं वा किमपि तत्र नापेक्षते इत्यर्थः। अयमर्थः भवता सर्वेष्वपि निषेधवाक्येषु अनिष्टसाधनत्वं लिङ्गर्थतया अभ्युपेयते। तेन अतिरात्रे षोडशनमित्यादि विधिनिषेधवाक्यार्थयोर्विरोधः प्रसज्यते। अतएव ज्योतिष्टोमेन न यजेत इति लौकिकवाक्यस्य प्रामाण्यमापद्यते अबाधितार्थबोधकत्वात् इति परमते इदमुच्यते। नैयायिकानां मते किमस्ति, भवता नैयायिकेन सर्वेष्वपि निषेधवाक्येषु अनिष्टसाधनत्वं लिङ्गर्थतया अभ्युपेयते। यावन्ति निषेधवाक्यानि सर्वत्र अनिष्टसाधनत्वं भवता लक्ष्यते इत्युक्तं पूर्वं। तत्र विवेकः न कृतः। कीदृशनिषेधस्थले अनिष्टसाधनत्वं, कीदृशनिषेधस्थले बलवदनिष्टसाधनत्वम् इति भवताम् इदं नास्ति। तद् अङ्गीक्रियते चेदपि नातिरात्रे इत्यत्र श्रमः अस्ति। अत्र युष्माभिर्विवेकः न सम्पादितः अस्ति। अतः अविशेषात् सर्वत्र अनिष्टसाधनत्वमेव लिङ्गर्थतया अभ्युपेयते। तेन अतिरात्रे षोडशनिमित्यादि विधिनिषेधवाक्यार्थयोर्विरोधः सञ्जातः। इष्टसाधनत्वम् अनिष्टसाधनत्वम् इत्येवं विरोधः सञ्जातः। सतिसम्भवे तद्वारणीयं, विरोधः प्रसज्यते। यतोहि इष्टसाधनत्वम् अनिष्टसाधनत्वम् एकत्र युज्यते शेन वाक्ये। अभिचारजनकत्वमप्यस्ति, अभिचारमहीनञ्च त्रिभिः कृच्छ्रैर्व्यपोहते इत्यादिना अनिष्टजनकत्वमपि अस्ति इति वक्तुं शक्यते। यद्यपि तथापि अत्र वचनान्तरेण तथा अवधारितम्। अत्र तथा किमपि तथा तद्विनापि उपपादयितुं शक्यते इत्यभिप्रायः। अतः विरोधः परिहर्तव्यः, विरोधः प्रसज्यते। अत एव ज्योतिष्टोमेन न यजेत इति लौकिकवाक्यस्य प्रामाण्यमापद्यते अबाधितार्थबोधकत्वात्।
अत्र विरोधः भवद्भिः सम्पाद्यते एव, विरोधः अस्ति एव। तद्वदत्रापि भवतु, ज्योतिष्टोमेन न यजेते इति लौकिकवाक्येऽपि भवतु विरोधः, पश्यामः इत्येवम् अभिप्रायेण अयं प्रश्नः अस्ति इति लौकिकवाक्यस्य प्रामाण्यम् आपद्यते। यतोहि भवता अतिरात्रे नातिरात्रे इत्यत्र विरोधः स्वीक्रियते इत्येवमेव वक्तव्यम्। इष्टसाधनत्वम् अनिष्टसाधनत्वम् इत्यादि द्वयमपि स्वीक्रियते इति वक्तव्यम्। तद् लौकिकवाक्येऽपि भवति, ज्योतिष्टोमेन न यजेति इत्यत्रापि प्रामाण्यमापद्यते, बाधितार्थः अत्र कश्चन नास्ति इत्येवम्। अस्मन्मते एवं भवन्मते दोषः, अस्मन्मते तु तथा नास्ति। अस्मन्मते तु नैघटितवाक्येषु सर्वत्र न अनिष्टसाधनत्वानुमितिः स्वीक्रियते, किन्तु रागतः प्राप्तकलञ्जभक्षणप्रतिषेधवाक्येष्वेव तत् अनिष्टसाधनत्वानुमितिः। विहितप्रतिषेधविषये तु न अनिष्टसाधनत्वानुमितिः, किन्तु निरुक्तरीत्या इतराङ्गैरेव क्रतुमहोपकारसिद्धिरेव अनुमीयते। अतः न तद्वाक्यद्वयस्य विरुद्धार्थबोधकत्वम् इति। अस्मद्रीतिः अन्यादृशी अस्ति। अस्मन्मते तु नैघटितवाक्येषु सर्वत्र अनिष्टसाधनत्वानुमितिः इति नास्ति। नैघटितवाक्यं सामान्यतः चिन्तयतु, पर्युदासहित्यादि मास्तु, निषेधपरः एव भवतु। अतिरात्रे षोडशनं नातिरात्रे षोडशनं गृह्णाति इति वा भवतु, नानृतं वदेत् इति वा भवतु, द्वयमस्ति। तत्र एकमस्ति रागतः प्राप्तं प्रतियोगिनं, रागतः प्राप्तं पदार्थं प्रतियोगित्वेन स्वीकृत्य, विधिप्राप्तं पदार्थं प्रतियोगित्वेन स्वीकृत्य नातिरात्रे इति। रागतः प्राप्तस्थले तु नानृतं वदेदित्येवम्। तत्र सर्वत्र मया अनिष्टसाधनत्वमिति नोच्यते, किन्तु रागतः प्राप्तकलञ्जभक्षणप्रतिषेधवाक्येष्वेव रागतः प्राप्त यत् कलञ्जभक्षणं तादृश तद्भक्षणप्रतियोगिकप्रतिषेधवाक्यस्यैव वाक्येष्वेव अनिष्टसाधनत्वानुमापकत्वं स्वीक्रियते, अन्यत्र न। तर्हि विधि प्राप्त प्रतियोगिकप्रतिषेधस्थले किम् इति चेत् तत्र उच्यते, विहितप्रतिषेधविषये तु न अनिष्टसाधनत्वानुमितिः, किन्तु निरुक्तरीत्या इतराङ्गैरेव क्रतुमहोपकारसिद्धिरेव अनुमीयते। यथा मूले उक्तम्, इतराङ्गैरेव षोडशग्रहणभिन्न अङ्गैरेव क्रतुमहोपकारः सिद्ध्यति इत्येवम् अनुमीयते। अतः तादृश अतिरात्र सम्बन्धीयः उपकारः सः षोडशिभिन्न इतराङ्गजन्यः इत्येवं तत्र षोडशग्रहण अजन्यत्वे सत् विपकारत्वात् इत्येवम् अनुमानं पूर्वमुक्तं, तदत्र अनुसन्धेयम्। अतः न तद्वाक्यद्वयस्य विरुद्धार्थबोधकत्वम्। इतराङ्गैरेव जायते ते एतद्वाक्यमुच्यते, तेनापि जायते इति तद्वाक्यमुच्यते इति कृत्वा, इतराङ्गैरपि जायते तेनापि जायते नाम फलाधिक्यम् ईषु दुन्नीयते, यतः विरोधपरिहारत्वम् इत्येवम्। अतः तद्वाक्यद्वयस्य विरुद्धार्थबोधकत्वं नास्ति। कयोः? अतिरात्रे षोडशनं गृह्णाति नातिरात्रे षोडशनं गृह्णाति इत्यनयोः वाक्ययोः विरुद्धार्थबोधकत्वं नास्ति इत्येवम्। वेदेव तथा विरुद्धार्थबोधकत्वम् अस्ति चेत् लौकिकवाक्येऽपि भवतु इति भवता वक्तुं न शक्यते। अत्र अस्माकं तत्र विरोधो नास्ति। संसर्गघटकतया लिङ्गर्थस्य कृतौ अन्वयाय स्वीकृतसंसर्गघटकतया, लिङ्गर्थः निवर्तन, तस्य कृतौ अन्वयः अपेक्षते स्वविषयिकज्ञानविशेषजन्य अनुमितिप्रयुक्त अभावप्रतियोगित्वमिति सामान्यतः संसर्गः। तादृशसंसर्गघटकीभूता या अनुमितिः, तादृश अनुमितिः एतादृशी अनुमितिः स्वीक्रियते। अतिरात्रजन्योपकारः षोडशग्रहणातिरिक्त अङ्गजन्यः, षोडशग्रहण अजन्यत्वे सति उपकारत्वादित्येवं रीत्या अनुमानं भवति। उक्तानुमित्य षोडशग्रहणाभावेऽपि इतराङ्गैरेव अतिरात्र क्रतुमहोपकार अनुमित्या, उक्तविध अनुमित्या प्रवृत्त्यभावोपपत्ति, प्रवृत्त्यभावः सम्पादनीयः निषेधेन, स च यथा कथञ्चित् यथा योग्येन रूपेण नेतुं शक्यते तथा उन्नयामः इत्यभिप्रायः। तादृशानुमित्यैव प्रवृत्त्यभावोपपत्तौ, षोडशग्रहणे प्रवृत्त्यभाव उपपत्तौ, निषेधेन प्रवृत्त्यभावः सम्पादनीयः, सः अस्माभिः सम्पादितः, विरोधं विनैव सम्पादितः इत्येवम् इति। तत्र अतः अनिष्टसाधनत्व अननुमानात्, तत्र अनिष्टसाधनत्व अननुमानात् इति, तत्र नाम नातिरात्रे षोडशनं गृह्णाति इत्यत्र निषेधवाक्ये अनिष्टसाधनत्व अननुमानादिति, न तद्वाक्यद्वयार्थस्य विरोधः, एवञ्च न अस्माकं मते दोषलेशोऽपि इति भावः, अत्र ईषदपि दोषो नास्ति। अनन्तरम् अत एव विद्युत्तरनिषेधे इत्येवं, तत्र वैदिकस्थले कथम्
ज्योतिष्टोमेन न यजेत इति लौकिकवाक्यस्य अप्रामाण्यं निरूपयति अत एवेति। इतः आरभ्य अंशद्वयम् अनेन वक्तव्यमस्ति मीमांसकमते यत् अतिरात्रे नातिरात्रे इत्यनयोः वाक्ययोः विरोधो नास्ति। ज्योतिष्टोमेन न यजेत इति वाक्यस्य च विरुद्धार्थबोधकत्वं नाम बाधितार्थबोधकत्वम् अस्ति इति वक्तव्यम्। तदर्थम् अत एव इत्यादि आरब्धम् इत्येवम्। प्रथमः अंशः समाप्तः। द्वितीयांशः ज्योतिष्टोमेन न यजेत इति लौकिकवाक्यस्य अप्रामाण्यं निरूपयति। प्रामाण्यं कथं वक्तव्यम् इति निरूपणार्थम् आरब्धम् अत एवेति। रागतः प्राप्तकलञ्जभक्षणादिनिषेधवाक्येष्वेव अनिष्टसाधनत्वानुमिते स्वीकारादेवेत्यर्थः। क्व अनिष्टसाधनत्वानुमिते स्वीक्रियते? रागतः प्राप्तकलञ्जभक्षणादिनिषेधवाक्येष्वेव अनिष्टसाधनत्वानुमितिः नान्यत्र इति यस्मादस्माभिः पूर्वं स्वीकृतं तस्मादेव विद्युत्तरनिषेधे इत्येवम्। नातिरात्रे षोडशनं गृह्णाति ज्योतिष्टोमेन न यजेत इत्यादौ उभयत्रापि विधिः प्रथमतः प्रवर्तते। अतिरात्रे षोडशनं गृह्णाति ज्योतिष्टोमेन स्वर्गकामे यजेत इति विधिः प्रथमतः प्रवर्तते। तदुत्तरकाले अयं निषेधः। अतः विद्युत्तरनिषेधः एकं वैदिकं वाक्यम् एकं लौकिकं वाक्यं। सर्वत्र वेदे लोके च विधिप्रमित इष्टसाधनत्व अभावस्यैव बोधनात् विधिप्रमितं यदिष्टसाधनत्वं तदभावः वक्तव्यः। विधिना अतिरात्रे षोडशनं गृह्णाति ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यादि विधिना विधिः कः इत्येवं तत्र निरूपितम्। अतिरात्रे षोडशनं गृह्णाति इति प्रथमस्थले अनन्तरं ज्योतिष्टोमेन स्वर्गकामो यजेत ज्योतिष्टोमेन न यजेत इत्यत्र ज्योतिष्टोमेन स्वर्गकामो यजेत इति प्रथमवाक्येन षोडशग्रहणस्य प्राप्तिः द्वितीयवाक्येन ज्योतिष्टोमस्य प्राप्तिः इत्येवम् इत्यादिना विधिना प्रमितं यदिष्टसाधनत्वं षोडशग्रहणम् अतिरात्रोपकारकम् इति ज्योतिष्टोमः स्वर्गजनकः इत्येवम् इष्टसाधनत्वं यत् प्रमितं तदभावस्यैव बोधनात् तादृशसाधनत्वं नास्ति इत्येवं बोध्यते। एव शब्देन अनिष्टसाधनत्वस्य व्यावृत्तिः। अत्रापि इष्टसाधनत्व अभावस्यैव बोधनात् न त्वनिष्टसाधनत्वस्य इत्येवम् एवकारेण अनिष्टसाधनत्वस्य व्यावृत्तिः क्रियते। द्वयोः प्रयोगभेदेन वैदिकत्वे प्रयोगभेदेन प्रामाण्योपपत्तावप्यस्ति अस्ति। द्वयोः इत्यस्य विधिनिषेधयोरुभयोरपि विधिर्वा भवतु निषेधो वा भवतु उभयोरपि प्रामाण्यं वक्तुं शक्यते। वैदिकत्वे वेदबोधितत्वम् अत्र द्वयोः यदि वैदिकत्वम् अस्ति चेदित्यभिप्रायेण वैदिकत्वे सति प्रामाण्योपपत्तिः सम्भाव्यते इत्येवं। तत्र यद्यपि सति सप्तमी यत्र अस्ति तद् हेतुपरत्वेन वैदिकत्वादेव प्रामाण्यम् अस्माभिर्निरूप्यते इत्येवम्। यतोहि उभयोः समबलत्वम् अस्ति इति कृत्वा अतः तत्र हेतुगर्भः सप्तमी अस्ति। तादृश वैदिकत्वे सति इति स्थितिविशेषः निरूप्यते इति भाति, परन्तु हेतुगर्भस्थितिविशेषः अस्ति अयं वेदबोधितत्वे इत्येवं। प्रामाण्योपपत्तावपि उभयोरपि समबलेन प्रयोगभेदेन उभयोरपि प्रामाण्यम् उपपद्यते। समबलत्वम् अस्ति उभयोः वाक्ययोः वैदिकत्वादेव, तस्मात् प्रयोगभेदेन उभयोरपि प्रामाण्यम् उपपादयितुं शक्यते इत्यभिप्रायः। यथा अतिरात्रे षोडशग्रहण अग्रहणयोः दृष्टान्तः। प्रतिषेधपर्युदास अर्थवाद असम्भवात् अगत्य कर्णाकरणयोर्विकल्पः। नातिरात्रे इति वाक्यं प्रतिषेध पर्युदास अर्थवादाद्यसम्भवात् अन्यथा प्रतिषेधो नाम तत्र नाम प्रतिषेधः सम्भवात् इति वक्तुं न शक्यते। प्रतिषेधः एव तत्र अस्ति, पर्युदासः न सम्भवति। नाम कः अर्थः? अतिरात्रभिन्ने षोडशग्रहणं कर्तव्यम् इत्येवम्। नाम अतिरात्रे न कर्तव्यम् इत्युच्यते एव, अतिरात्रे गृह्णाति इत्येव अस्ति। तर्हि अतिरात्रभिन्ने इति उक्त्वा किं भवता नूतनं सम्पाद्यते? न भवति। लक्षणा स्यात्, लक्षणापि स्यात्, अतिरात्रभिन्ने इत्युक्त्वा प्रयोजनमपि नास्ति। अतिरात्रेपि षोडशग्रहणमस्ति एव किल, अतिरात्रभिन्ने इति पुनः किमर्थमुच्यते? अतिरात्रप्रकरणे अतिरात्रभिन्ने षोडशग्रहणम् इत्यादि अपेक्षा नास्ति। अस्तु, षोडशिनम् इत्यत्र अतिरात्रे षोडशिभिन्नं गृह्णाति। अस्तु, षोडशिभिन्नं गृह्णात्येव, नूतनं किं बोधितम् इति चेत् न भोः षोडशिनः ग्रहणं नापेक्षते इति वक्तव्यं। षोडशिभिन्नमेव गृह्णाति न षोडशिनम् इत्येव।
अयमपि अंशः बाधितः किल। अतिरात्रे षोडशिनं गृह्णाति इति स्पष्टतया विधिरस्ति। अतः अतिरात्रभिन्ने एव षोडशिनं गृह्णाति इत्यपि वक्तुं न शक्यते अतिरात्रे षोडशिनं गृह्णाति इति अस्ति वाक्यम्। अतिरात्रभिन्नेपि गृह्णाति इत्यपि वक्तुं न शक्यते अतिदेशेनैव प्राप्तिरस्ति, नूतनः अंशः अत्र न कश्चिदस्ति। अतिरात्रे षोडशि भिन्नमेव गृह्णाति इति वक्तुं न शक्यते अतिरात्रे षोडशिनं गृह्णाति इति वाक्येन सह विरोधः स्यात्। अतिरात्रे षोडशि भिन्नमपि गृह्णाति इति यदि उच्यते तद् उक्तत्वादेव गृह्यते। षोडशि भिन्न उक्त्यादि उक्त्यग्रहः ऐन्द्रवायव मैत्रावरणादिग्रहाः गृह्यन्ते एव, तत्र किं नूतनम् इत्येवं स्यात्। अतिरात्रे षोडशिनः ग्रहणातिरिक्तं करोति। अतिरात्रे षोडशिनः ग्रहणं त्यक्त्वा अन्यदेव करोति इत्यदि उच्यते। अतिरात्रे षोडशिनं गृह्णाति, ग्रहणं त्यक्त्वा अन्यदेव करोति, तर्हि गृह्णाति इति विधेः व्यर्थता स्यात्। अस्तु, तर्हि अन्यथा वदामः। अतिरात्रे षोडशिनः ग्रहणभिन्नमपि करोति। एवं सत्यं भोः, षोडशिनः ग्रहणभिन्नं स्तोत्रं शस्त्रं, षोडशिस्तोत्रं षोडशशस्त्रं क्रियते एव। तर्हि षोडशि भिन्नमपि तत्तद्वाक्यबलादेव क्रियते, तत्र भवता किमर्थं नूतनं किमुच्यते इत्येवं स्यात्। अतः सर्वत्र अतिरात्रभिन्ने एव षोडशिनं गृह्णाति, अतिरात्रभिन्ने अपि षोडशिनं गृह्णाति, अतिरात्रे षोडशिनमेव गृह्णाति, अतिरात्रे षोडशिनमपि गृह्णाति, अतिरात्रे षोडशिनः ग्रहणभिन्नमेव करोति, अतिरात्रे षोडशिनः ग्रहणभिन्नमपि करोति इत्येवं षोढापि पर्युदासः वक्तुं न शक्यते। अर्थवादस्तु सुतरां नेष्यते। यतोहि नूतनांशबोधकत्वच्छायात्वस्ति इति, तस्मात् अगत्य विकल्पः एव तत्र स्वीक्रियते इत्येवं। प्रतिषेधस्तु इष्यते, अस्तु, प्रतिषेधः इत्यादि लिखितं, प्रतिषेधस्तु इष्यते करणाकरणयोर्विकल्पः, अतः प्रयोगभेदमादाय सार्थक्योपपादनं कर्तुं शक्यते। प्रतिषेध अर्थवत्वाय अकरणेऽपि क्रतुसिद्धिरस्ति इति कल्प्यते। निषेधस्य सार्थक्यं वक्तव्यं, तस्मात् अकरणेऽपि क्रतुसिद्धिरस्ति, तदेव उक्तम्। अतिरात्रोपकारः षोडशिग्रहणभिन्नाङ्गजन्यः, षोडशिग्रहण अजन्यत्वे सत्युपकारत्वादित्येवम्। अतः तद्विनैव क्रतुसिद्धिरस्ति इत्येवम् उन्नेतुं शक्यते। विधेः अपि सार्थक्यं वक्तव्यं। यदि प्रतिषेधः अस्ति पूर्वोक्ते रीत्या प्राक्कक्षायां यथा उक्तं, तत्र प्रेक्षावतां प्रवृत्तिर्न स्यात्। अन्यथा सिद्धे पदार्थे रासभातु प्रेक्षावतां प्रवृत्तिरेव नास्ति, सामग्रीसम्पादनादि प्रवृत्तिरेव नास्ति, ततः विधेः व्यर्थता स्यात् इत्येतदर्थं विध्यर्थवत्वाय च अनुष्ठाने फलभूयस्त्वं कल्प्यते। यदि षोडशिग्रहणं क्रियते फलाधिक्यमस्ति, तद्विनापि सम्भवति सत्यं, षोडशिनं यदि गृह्णाति तर्हि फलाधिक्यं भवति इत्येवं। यथा तृणविशेषमादाय आमे यदि घटः स्थाप्यते तर्हि रूपविशेषः लभ्यते, फलाधिक्यमस्ति इत्येवम्। अतः तादृशवैजात्यं किञ्चित् अपेक्षते चेत्, कार्येषु वैजात्यम् अपेक्षते चेत् सामग्र्यमपि किञ्चित् वैजात्यम्। अतः सामान्यतः यत्किञ्चित् रूपविशिष्टघटजनने कपालादि अपेक्षा सम्यक् अस्ति, परन्तु यदि विजातीयरक्तरूपविशिष्टैव दृढः घटः अपेक्षते इति यदि स्वीक्रियते तर्हि तत्र आमस्थापनकाले तृणविशेषोऽपि स्थापनीयः भवति। तृणविशेषे स्थापिते एव तत्र अत्यन्तं रक्तता आयाति इत्येवमस्ति स्थितिः। अतः कार्ये यदि भवतां वैजात्यम् अपेक्षते तर्हि सामग्र्यमस्य प्रवेशः युज्यते इत्यपि लोकसिद्धम्। यद्यपि तृणविशेषः सामान्यतः तत्र अनपेक्षितः एव भवति, तद्विनापि कार्यं सिद्ध्यति, तथापि यदि रक्तरूपी घटः एव अभिप्रेतः तर्हि तृणविशेषं संस्थाप्यैव भवता पाकः कर्तव्यो भवति, आमे घटे स्थापनीयो भवति इत्येवम्। अतः अन्यथा सिद्धेऽपि पदार्थे कदाचित् प्रवृत्तिर्भवति। घटं प्रत्यन्यथा सिद्धः स्यात्, परन्तु रूपी घटः यः नाम अपेक्षित रक्तरूपी घटनिष्पत्त्यर्थं तृणविशेषस्य अपेक्षा अस्ति इत्येवं रीत्या तत्र अन्यथा सिद्धस्यापि कदाचित् उपादानं सम्भवति कार्यान्तरं बुद्धौ निधाय। तद्वदत्रापि विधेः सार्थक्यं सम्पादनीयमस्ति इति कृत्वा फलभूयस्त्वम् अस्माभिः कल्प्यते इत्येवम्।
अतः उभयोरपि प्रामाण्यं सिद्ध्यति इत्येवम् अभिप्रायः। अतः उभयोरपि प्रामाण्यं सिद्ध्यति तत्र तथा स्वीकारेऽपि इत्यर्थः। तत्र नाम तादृशवैदिकस्थले तथा ग्रहणाग्रहणयोर्विकल्पः स्वीक्रियते चेदपि ज्योतिष्टोमेन न यजेत इत्यस्मिन् बोधनात् द्वयोः वैदिक प्रामाण्योपपत्तावपि इत्यस्ति। अतः तत्र तथा स्वीकार्येऽपि ज्योतिष्टोमेन न यजेत इत्यस्य अप्रामाण्यम् उपपादयति श्रौतविधिविरोधे इति। श्रौतविधिविरोधे लौकिकवाक्यस्य अप्रामाण्यं नानुपपन्नम्। श्रौतेन विधिना विरोधे इत्यर्थः। लौकिकवाक्यस्य ज्योतिष्टोमेन न यजेत इति वाक्यस्य अप्रामाण्यम् उपपादयितुं शक्यते। अप्रामाण्यं नानुपपन्नम् इति कः अर्थः? ज्योतिष्टोमेन स्वर्गकामो यजेत इति विधिना ज्योतिष्टोमयागे इष्टसाधनत्वं बोध्यते इति। तत्र पूर्वमेव विधिः प्रथमतः विधिः प्रवर्तते इति स्थितिः। अतः ज्योतिष्टोमेन स्वर्गकामो यजेत इति विधिना ज्योतिष्टोमयागे इष्टसाधनत्वं बोध्यते इति स्पष्टमेव अस्ति। उभयोर्मते नैयायिकानां मते वा भवतु मीमांसकानां मते। नैयायिकानां च पदार्थविधये इष्टसाधनत्वम् उपस्थितं भवति। मीमांसकानां तु तत्र अनुमित्य इष्टसाधनत्वं गृह्यते एवं। ज्योतिष्टोमेन न यजेत इति लौकिकवाक्येन तत्र इष्टसाधनत्वाभावः बोधनीयः पूर्वमेव उक्तं। तदभावः तत्र वक्तव्यः स्यात् इत्येवं। परन्तु तथा अभावः वक्तुं न शक्यते, स च श्रुतिविरुद्धः अस्ति इत्येवम्। अतः श्रुतिविरुद्धार्थबोधकत्वेन लौकिकवाक्यस्य अप्रामाण्यं सेत्स्यति। प्रबलेन वाक्येन इष्टसाधनत्वम् अवधारितं चेत् दुर्बलम् आगत्य अनिष्टसाधनत्वमस्ति तद्विरुद्ध इष्टसाधनत्वाभावः अस्ति इत्यादि वक्तुं न शक्यते। अनिष्टसाधनत्वमिति न अनुमीयते। इदं पूर्वमुक्तं मया दोषात् अनिष्टसाधनत्वमिति उक्तं। तत्र इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यनुमितिः इत्युक्तं। तस्मात् अनिष्टसाधनत्वानुमितिरिति न, तद्विनैव ज्योतिष्टोमयागं विनैव स्वर्गस्येत्स्यति इति वक्तव्यं। तत्र प्रबलेन विधिना विरोधः अस्ति इति कृत्वा अयमंशः साधयितुं न शक्यते। यथा न कलञ्जं भक्षेदिति श्रुतिविरुद्धार्थबोधकतया तृप्तिकामः कलञ्जं भक्षेदिति लौकिकवाक्यस्य अप्रामाण्यं तद्वत्। पूर्वं निरूपितं न कलञ्जं भक्षेदिति अनिष्टसाधनत्वम् अवधारितं चेत् तृप्तिकामः कलञ्जं भक्षेदित्यनेन इष्टसाधनत्वं वक्तुं न शक्यते। बाधितार्थबोधकत्वात् इदं वाक्यम् अप्रमाणं। श्रुतिविरुद्धार्थबोधकत्वात् बाधितार्थबोधकत्वं तद्वशाच्च अप्रामाण्यं तद्वदत्रापि। ज्योतिष्टोमेन इति श्रुतिविरुद्धार्थबोधकत्वात् न यजेत इति वाक्यस्य बाधितार्थबोधकत्वं बाधितार्थबोधकत्वादेव अप्रामाण्यम्। एवं द्वयोः विधिनिषेधयोः श्रौतत्वे प्रयोगभेदेन व्यवस्थया प्रामाण्यमुपपादयितुं शक्यते। अन्यतरस्य लौकिकत्वे निषेधः वैदिकः, विधिः लौकिकश्चेत् तद्विरुद्धः अस्ति चेत् लौकिकम् अप्रामाणिकम्। विधिः वैदिकः, निषेधः लौकिकश्चेत् लौकिकम् अप्रामाण्यं भवति। अतः अन्यतरस्य लौकिकत्वे तस्य श्रुतिविरुद्धार्थबोधकत्वात् अप्रामाण्यं सेत्स्यति इति न काचिदनुपपत्तिरस्मन्मते इति। अतः मीमांसकमते दोषः अपि नास्ति इत्येवं निरूपणं कृतम्। तदुत्तरकाले एकदेशीपक्षः एतेन इत्यादि अस्ति। तार्किकाभिमतः पूर्वोक्तनिषेधवाक्यार्थम् अनूद्य निराकरणम्। एतेन इष्टोत्पत्ति दुःख अधिक दुःख अजनकत्वमेव शक्त्या लक्षणया वा नै समभिव्याहारे लिङ्गाद्यर्थः। एतेन अपास्तमित्यत्र अन्वयः अस्ति। तार्किकाणां मतम् इष्टोत्पत्तिनान्तरीयक दुःख अधिक दुःख अजनकत्वमेव शक्त्या लक्षणया वा नै समभिव्याहारे लिङ्गाद्यर्थः। नाम बलवदनिष्ठ अननुबन्धित्वं से परिष्कारः पूर्वमेव स्पष्टः अस्ति। इष्टोत्पत्तिनान्तरीयक दुःखापेक्ष्य अधिक दुःख अजनकत्वम् अस्ति। नान्तरीयकं दुःखं पाककरणकाले हस्तज्वलनमित्यादि, यागकरणकाले उपवासादि जन्यदुःखं, तद् अधिकदुःख अजनकत्वम् अस्ति इत्येवम्। अयमेव शक्त्या लक्षणया वा नै समभिव्याहारे लिङ्गाद्यर्थः। शक्त्या वा भवतु लक्षणया वा भवतु, तत्र शक्त्या इति प्रथमतः त्रिषु शक्तिः इत्येवम् उक्तमासीत्, अतः शक्त्या इति। अयं पक्षः अस्माभिः
खण्डितः बलवदनिष्ठ अननुबन्धित्व ज्ञानं प्रवृत्तिं प्रति न कारणम् अपितु अनुबन्धित्वज्ञानं प्रतिबन्धकं तदभावः कारणमिति पक्षः खण्डितः। तस्मात् शक्य इति मास्तु, नैसमभिव्याहारस्थले अस्माभिः लक्षणया स्वीक्रियते इत्येवम्। अतः एवम् अजनकत्वमेव शक्त्या लिङ्गाद्यर्थः अथवा अजनकत्वमेव लक्षणया नैसमभिव्याहारे लिङ्गाद्यर्थः इत्येवम्। नैसमभिव्याहारे लक्षणया लिङ् शब्देन एतादृश अजनकत्वं स्वीक्रियते, बोध्यते इत्येवं, पदेन बोध्यते इत्येवम्। शक्तिपक्षः खण्डितः इति कृत्वा नैसमभिव्याहारेव अयं लक्ष्यते, तत्काले स्थलविशेषे लक्ष्यते। स च लक्षितः अर्थः इष्टोत्पत्तिनान्तरीयकदुःखादिकदुःख अजनकत्वरूप अर्थः अभावे अन्वेति, नयर्थे अभावे अन्वेति। स च अभावः धात्वर्थे अन्वेति इति स्थितिः। तदत्रोक्तं तदभावः तादृशदुःखजनकत्वरूपः बलवदनिष्ठ अनुबन्धित्वं नयर्थः। अभावः नयर्थः, सः लिङ्गालक्षितः यः अर्थः अस्ति अजनकत्वं, सः तद् अजनकत्वं यदि अभावेन्वेति तर्हि जनकत्वमिति लभ्यते। तदेव उक्तं तादृशदुःखजनकत्वरूपः बलवदनिष्ठ अननुबन्धित्वपदार्थः नयर्थः। तस्य च धात्वर्थे अन्वयः, तस्य नाम तादृश अनुबन्धित्वं यदस्ति लिङ्गर्थः अभावे अन्वेति, तादृश अभावार्थः धात्वर्थे अन्वेति इत्येवम्। तस्मात् तस्य च धात्वर्थे अन्वयः। तर्हि धात्वर्थः कीदृशो जातः? बलवदनिष्ठ अनुबन्धी इत्येवम् अवगम्यते। न अतः लौकिकवाक्यस्य प्रामाण्यापत्तिः निर्मूलत्वात् इत्येवम्। लौकिकं वाक्यं ज्योतिष्टोमेन न यजेत इति लौकिकं वाक्यं पूर्वं स्वीकृतमासीत्। ज्योतिष्टोमेन न यजेत इत्येवं वाक्यं। तादृशवाक्यस्य अस्माभिः प्रामाण्यं वारयितुं शक्यते। कथम् इति चेत् विधितः इष्टसाधनत्वम् अवधारितमस्ति। प्रबलेन विधिना इष्टसाधनत्वं, ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यनेन विधिना इष्टसाधनत्वम् अवधारितमस्ति। तर्हि तादृशविद्युत्तरनिषेधः अस्ति, लौकिकः निषेधः, ज्योतिष्टोमेन न यजेत इति निषेधः। तादृशनिषेधः निषेधस्थले नै समभिव्याहारः अस्ति इति कृत्वा लक्षणया यजेत इत्यत्र लिङ्गः लक्षणया अननुबन्धित्वं बलवदनिष्ठ अननुबन्धित्वरूपार्थः बुध्यते। तस्य नयर्थे अभाव्यन्वयः अनुबन्धित्वमिति जातं। तादृश अनुबन्धि बलवदनिष्ठ अनुबन्धी यागः, ज्योतिष्टोमा भिन्नः यागः बलवदनिष्ठ अनुबन्धी, तादृश अनुबन्धि यागानुकूलकृतिमान् इत्येवं बोधो भवति इति वक्तव्यं। तादृश यागानुकूलकृतिमान् इति वक्तव्यम्। परन्तु तत्र इष्टसाधनत्वं प्रमाणान्तरेण अवधारितमस्ति इति कृत्वा बलवदनिष्ठ अनुबन्धित्वं लौकिकेन वाक्येन वक्तुं न शक्यते इति कृत्वा तत्र दोषः आपादयितुं शक्यते, वारणं प्रामाण्यं वारयितुं शक्यते। तत्र शक्त्या इति पक्षे तु ज्योतिष्टोमयागे ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यनेन वाक्येन ज्योतिष्टोमयागे धात्वर्थे बलवदनिष्ठ अननुबन्धित्वमेव बुद्धं, तद्विरुद्धः अर्थः अनुबन्धित्वरूपः लौकिकेन वाक्येन उच्यते इति कृत्वा प्रामाण्यं वारयितुं शक्यते, सुलभतया शक्यते। यदि तु विधिस्थले बलवदनिष्ठ अननुबन्धित्वं नैव अर्थः इति स्वीक्रियते, नैसमभिव्याहारे एव लक्षणया सः अर्थः बुध्यते इति यदि उच्यते चेदपि तत्र विधिना बलवदनिष्ठ अननुबन्धित्वं न बुद्धं चेदपि इष्टसाधनत्वं तु बुद्धमासीत्। तादृश इष्टसाधनत्वं प्रबलेन विधिना बुद्धं चेत् बलवदनिष्ठ अनुबन्धित्वं दुर्बलेन लौकिकेन वाक्येन उन्नेतुं न शक्यते इत्येवम्। यत्र सामान्यतः प्रबलेन प्रमाणेनैव यदि उच्यते शीनयागे तर्हि तत् स्वीक्रियते, परन्तु अत्र दुर्बलवाक्यस्य बलवदनिष्ठ अनुबन्धित्वम् इति उच्यते तर्हि प्रबलावधारित इष्टसाधनत्वेन विरोधः भवति इति कृत्वा तादृशविरोध बाधितार्थ बोधकत्वात् लौकिकस्य वाक्यस्य प्रामाण्यं वारयितुं शक्यते। अतः यस्मात् एतादृश अर्थः अस्माभिरन्वयः स्वीक्रियते, तादृश अन्वये स्वीक्रियमाणे
लौकिकवाक्यस्य बाधितार्थबोधकत्वात् अप्रामाण्यं वक्तुं शक्यते न प्रामाण्यापत्तिः निर्मूलत्वात् अत्र उच्यमानः यः अंशः बलवदनिष्ठ अनुबन्धी अयं यागः इति तत्र किञ्चित् मूलं नास्ति यतोहि विधिः मूलमिति चेत् वेदः मूलं चेत् वेदे इष्टसाधनत्वमेव उक्तमस्ति बलवदनिष्ठ अनुबन्धित्वं नोक्तम् अतः निर्मूलत्वात् अत्र मूलं किञ्चित् नोपलभ्यते अस्य वाक्यस्य सामान्यतः अर्थं बुद्ध्वा वाक्यरचना इति वक्तव्यम् अर्थज्ञानम् अनुभवात्मकं प्रमात्मकं वा भ्रमात्मकम् अनुभव इत्यपेक्ष प्रमात्मकं वा भ्रमात्मकं वा सम्भाव्यते यथार्थज्ञानं वा अयथार्थज्ञानं वा किञ्चित् सम्भाव्यते तत्र यथार्थज्ञानम् इति वक्तुं न शक्यते यतोहि तत्र विशेषतः प्रत्यक्षादिकं न सम्भाव्यते शब्दे तु विशेषतः विरुद्धमेव ज्ञातमस्ति अनुमानादिकमपि तथा विशेषतः वक्तुं न शक्यते लिङ्गं नास्ति यत्र प्रबलं स्मृतिवाक्यम् अतः किञ्चिदस्ति चेत् वक्तुं शक्यते तथा तु अत्र नास्ति अतः परिशेषादेव भ्रममूलकत्वम् इत्येव अस्य वाक्यस्य अवगम्यते अर्थं बुद्ध्वा नाम अर्थज्ञानं भ्रमात्मकं ज्ञानं तद्रीत्य आहार्यं वा स्यात् तद्रीत्य अयं शब्दप्रयोगं करोति अतः अत्र सन्मूलकत्वं नास्ति इत्येवं निर्मूलत्वात् इति यन्मतम् अतः अस्माभिः एवं रीत्या परिष्कारः स्वीक्रियते चेत् ज्योतिष्टोमेन नयजेत इत्यस्य वाक्यस्य प्रामाण्यं वारयितुम् अस्माभिरपि शक्यते इत्येतत् यन्मतं तद् वास्तवम् किमर्थं यद्यपि युष्माभिः ज्योतिष्टोम न नयजेत इत्यस्य वाक्यस्य प्रामाण्यं वारयितुं शक्येत अपि तथापि नातिरात्रे षोडशिनं गृह्णाति इत्यस्य वाक्यस्य कथञ्चिदपि सार्थक्यं प्रतिपादयितुं न शक्यते इत्यादावपि तदापत्तेः नातिरात्रे षोडशिनं गृह्णाति इत्यादावपि तदापत्तेः इत्येवं भवता किमुक्तं नयि समभिव्याहारे लिङ्ग शक्त्या वा लक्षणया वा बलवदनिष्ठ अननुबन्धित्वं बुध्यते अत्रापि नयि समभिव्याहारः अस्ति नयि समभिव्याहारतः लिङ् अस्ति लिङ् इत्युपलक्षणम् आदिशब्दः अत्र प्रयुक्तः अस्ति आदिशब्देन लोट् इत्यादीनां ग्रहणं लेट् इत्यादिस्यापि ग्रहणम् अतः नयि समभिव्याहृत लेट् प्रत्ययः अत्र अस्ति तस्य बलवदनिष्ठ अननुबन्धित्वमित्यर्थः यदि बलवदनिष्ठ अननुबन्धित्वस्य नयर्थे अभावेऽन्वयः बलवदनिष्ठ अनुबन्धित्वमिति लब्धं स च ग्रहणे अन्वयति धात्वर्थे इति तर्हि ग्रहणं षोडशि ग्रहणं बलवदनिष्ठ अनुबन्धि इति भवति तर्हि विधि बल तत्र अतिरात्रे षोडशिनं गृह्णाति इत्यस्मिन् स्थले बलवद् इष्टसाधनत्वम् अवधारितम् अत्र तावत् बलवदनिष्ठ अनुबन्धित्वम् अवधार्यते इत्येवमापत्तिः तथा सति पूर्वोक्तदोषः एव भवति पूर्वोक्तदोषः नाम अत्र निरूपितम् इत्यनेन क्रतुगतवैगुण्यरूप अनिष्टसाधनत्वम् उच्यते वा इत्येवं तथा सति विरोधो भवति बलवदनिष्ठ अनुबन्धित्वमित्यस्य क्रतुवैगुण्यरूप अनिष्टसाधनत्वमित्युच्यते वा नरकादिसाधनत्वमित्युच्यते वा इत्येवं द्वेधा नरकादिसाधनत्वं भवता उन्नेतुं न शक्यते यतोहि इदं क्रतुप्रकरणे पठितमस्ति क्रत्वर्थः अयं निषेधः अतः नरकादिसाधनत्वम् इत्येवं वक्तुं न शक्यते परिशिष्यते क्रतुगतवैगुण्यरूप अनिष्टसाधनत्वम् इत्येव अवशिष्यते तथा सति विरोधः भवति एकस्यैव कृतसाद्गुण्यवैगुण्यजनकत्वविरोधः विरोधपरिहारार्थं कस्यचित् आधिक्यं न्यूनमित्यादि कल्प्यते तर्हि साद्गुण्यस्य यदि आधिक्यं नित्यवत् करणापत्तिः यदि अन्यस्य आधिक्यं वैगुण्यस्य आधिक्यम् इति यदि स्वीक्रियते नित्यम् अकरणमेव स्यात् अतिरात्रे षोडशिनं गृह्णाति इति वाक्यस्य अत्यन्तं वैयर्थ्यमापद्येत उभयथापि श्रमः नरकसाधन अतः एतत् सर्वांशे कृतगतवैगुण्यरूपमित्यादि सर्वांशे श्रमः भवति अतः प्रकरणमुल्लङ्घ्य अस्माभिः किं स्वीक्रियते नरकरूप अनिष्टसाधनत्वमित्येवं यदि स्वीक्रियते तर्हि पुनः अत्र अतिरात्रे षोडशिनं गृह्णाति इत्यस्मिन् स्थले तस्य अनुष्ठानं नैव प्रसज्येत यतोहि पुरुषार्थतया प्रत्यवायः भवति इति यदि जानन्ति तर्हि पुनः कर्तुङ्गतया तस्य अनुष्ठानं कदाचित् न भवति इत्येवम् अत्र पुनः एवमपि चिन्तयितुं शक्यते अयं पदार्थः प्रतियोगी अतिरात्रि षोडशग्रहणं पुरुषार्थत्वेन कृत्वर्थत्वेन प्राप्तः इति कृत्वा निषेधोऽपि कृत्वर्थत्वेनैव सामान्यतः वक्तव्यः इत्यादि वक्तुं शक्यते परन्तु पुरुषार्थत्वेनापि निषेधः सम्भाव्यते नानृतं वदेत् इति निषेधः पुरुषार्थनिषेधः वर्तते
अथवा न मलवद्वाससा संवदेति इति निषेधः पुरुषार्थनिषेधः। पुरुषार्थनिषेधमुल्लङ्घ्य क्रतुमध्ये कदाचित् भाषणं कर्तुं शक्येत इत्येवम्। तर्हि उल्लङ्घ्य निषेधोम् उल्लङ्घ्य अतिरात्रे षोडशी ग्रहणं कर्तव्यं। नाम नातिरात्रे षोडशिनं गृह्णाति इति वाक्यं पुरुषार्थनिषेधपरम् इति यदि स्वीक्रियते, नरकरूप अनिष्टसाधनम् इति चेत् पुरुषार्थनिषेधो भवति। सः यदि तथा एतत् अतिरात्रे षोडशी ग्रहणं करोति चेत् नरकं लभ्यते इति। अस्तु, नरकं भवतु, इदानीम् अहम् अतिरात्रे षोडशिनं गृह्णामि इति विचिन्त्य तेन ग्रहणं कर्तव्यं, निषेधस्य उल्लङ्घः कृतः। यदि निषेधः पुरस्क्रियते अतिरात्रे षोडशिनं गृह्णाति इति विधेरुल्लङ्घो भवति इति उभयतः पाशारज्जु। इति नरकरूप अनिष्टसाधनत्वमुच्यते उभयतः पाशारज्जु। एकं निषेधमुल्लङ्घ्य तेन अतिरात्रे षोडशिनं गृह्णाति इति विधेः सार्थक्यं वक्तव्यं। तथा सति आत्मनि प्रत्यवायो भवति। अनन्तरं पुनः निषेधः यदि पुरस्क्रियते विधेः उल्लङ्घस्य, न मम प्रत्यवायः मास्तु इति यदि चिन्तयति तर्हि अतिरात्रे षोडशिनं गृह्णाति विद्युक्तं सः नानुतिष्ठति इति कृत्वा क्रतोः वैगुण्यं स्यात् इत्येवम्। विधेः उल्लङ्घः भवति चेत् क्रतोः वैगुण्यं स्यात्। क्रतोः वैगुण्यमित्यस्य साद्गुण्यं न सिद्ध्यति, वैगुण्यमिति न वक्तव्यं। निषिद्धस्य अनुष्ठाने वैगुण्यं, विहितस्य अननुष्ठाने साद्गुण्याभावः। विहितस्य अनुष्ठाने सति साद्गुण्यम्, अनुष्ठानं न क्रियते चेत् तज्जन्य साद्गुण्यं वक्तुं न शक्यते इति साद्गुण्याभावः। अतः फलं न जायते इति उभयतः पाशारज्जुः। विधे निषेधस्य उल्लङ्घनं क्रियते चेत् नरकं लभ्यते, विधेः अतः विधेः अनुष्ठानं सम्भाव्येत परन्तु नरकं लभ्यते। निषेधस्य पुरस्कारं कृत्वा विधेरुल्लङ्घनं क्रियते क्रतोः साद्गुण्याभावः भवति इत्येवं फलजननं न भवति इत्युभयतः पाशारज्जु। अतः उभयथापि अत्र श्रमः अस्ति। तस्मात् एवम् अपि तत्र कल्पयितुं न शक्यते इत्येवम् अभिप्रायः अस्ति। अतः नातिरात्रे षोडशिनं गृह्णाति इत्यादावपि तदापत्तेः भवता बलवदनिष्ठ अनुबन्धित्वं नैसमभिव्याहृतलिङ्गस्थले अननुबन्धित्वं लक्षणयार्थः लिङ्गर्थः स अभावेन्वेति अभावः धात्वर्थेन्वेति चेत् ग्रहणं बलवदनिष्ठ अनुबन्धी इति भवति। तत्र बलवदनिष्ठमिति पदेन क्रतुवैगुण्यं स्वीक्रियते चेदपि श्रमः, नरकरूपमनिष्टं स्वीक्रियते चेदपि श्रमः। अतः अत्र भवता पूर्वोक्तः पक्षः यः अस्ति तादृशपक्षः अस्मिन् स्थले न घटते। नातिरात्रे षोडशिनं गृह्णाति इत्यस्मिन् स्थले अयं पक्षः न युज्यते इति। अतः एवमपि निरूपणं सार्वत्रिक अनुगमसम्पादकं न भवति इत्यभिप्रायः अत्र उक्तः। इत्येवं रूपेण तत्र तार्किकानां मतखण्डनमत्र कृतं। तदुत्तरकाले एतेन इत्यादि व्याख्यानं वर्तते। तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।